जयति श्रीवल्लभार्यो जयति च विठ्ठलेश्वरः प्रभुः श्रीमान् पुरुषोत्तमश्च तैश्च निर्दिष्टा पुष्टिपद्धतिर्जयति। जय श्रीकृष्णः सर्वेभ्यः। स्वामिनारायण सर्वोपरि इति अस्य वार्तामालायाः अनुवृत्त्याः क्रमेण अद्य अस्मिन् सत्रे एकं परममहत्त्वपूर्णं विषयं समुल्लङ्घ्य अधिगन्तव्यमस्ति। यत् गुरुः किं भगवतः अवतारः अस्ति वा न वा। गुरुः किं भगवतः अवतारः अस्ति वा न। एवञ्च वैदिकसनातनधर्मस्य केनापि गुरुणा वा आचार्येण वा स्वयम् आत्मानं भगवद्रूपेण प्रचारितं कृतमस्ति किम्। एवं सः स्वशिष्यान् आत्मनः एव इष्टदेवतारूपेण स्वशिष्यान् आत्मनः एव आत्मन एव इष्टदेवतारूपेण सेवा करोति इति उपदिष्टवान् वा इति एतेषां प्रश्नानां विशदीकरणाय विश्लेषणात्मकं चिन्तनम् अस्मिन् सत्रे करणीयमस्ति। पूर्वसत्रे मया अवतारः इति अस्य संकल्पनायाः चतुर्धा प्रकाराः विस्तरेण व्याख्याताः। अद्य तेषु प्रथमतया द्वौ प्रकारौ वस्तु प्रथमः वस्तुनिष्ठो उक्त्यनुसारः अवतारः। द्वितीय द्वितीये तु उपासनारूपेण कल्पितः अवतारः वा सत्यत्वेन अवतारः। उपासनारूपेण अवतारः वा वस्तुनिष्ठोक्त्य अनुसारः अवतारः इति एतयोः परिशीलनं सुसम्बद्धतया प्रदर्शयिष्ये। अधुनातनं सत्रं शास्त्रीय शास्त्रीय अधिकरण प्रकारेण अधिकरण शैली प्रकारेण शास्त्रीय अधिकरण प्रकारेण विन्यस्तं स्यात् यत्र पञ्चाङ्गानि भवन्ति। प्रथम विषयः विषयः यः पदार्थः वा तत्त्वं संशयविषयत्वेन उपस्थाप्यते। द्वितीये संशयः संशयः इति विषयवस्तुनि सम्भाव्यमानं विकल्पः। पूर्वपक्षः यः पक्षः प्रतिपक्षरूपेण स्थाप्यते। सिद्धान्तपक्षः यः पक्षः प्रमाणैः युक्तिभिश्च स्थापितः। आ, अन्ते संगतिः यः सम्बन्धः अन्यशास्त्रीय प्रमाणैः वा शास्त्रवाक्यैः सिद्धान्तस्य समार्थनाय प्रीयते। एवं हि अस्य सत्रस्य विषयः स्वामिनारायणसम्प्रदायस्य इष्टदेवता का। अस्य सत्रस्य विषयः स्वामिनारायणसम्प्रदायस्य इष्टदेवता का। संशयः स्वामिनारायणसम्प्रदाये कः उपास्यः कस्य मन्त्रः दीयते। कृष्णशरणमन्त्र वा स्वामिनारायणमन्त्रः।
इति संशयः। पूर्वपक्षः सहजानन्दस्वामी एव केवलम् इष्टदेवता। पूर्वपक्षः सहजानन्दस्वामी एव केवलम्। एवकार तु अन्य व्यवच्छेदक एवकारः अस्ति। अन्ययोग व्यवच्छेदार्थ एवकार अस्ति। सहजानन्दस्वामी एव केवलम् इष्टदेवता, राधा कृष्णौ तु न इति पूर्वपक्षः। सिद्धान्तपक्षः, सिद्धान्तपक्ष इति राधा कृष्णौ एव एवकार अन्ययोग व्यवच्छेदार्थ एवकार, राधा कृष्णौ एव अस्य संप्रदायस्य एकमेव उपास्यौ। शिक्षापत्र्यः प्रमाणे मन्त्रः अपि केवलं कृष्णशरणम्। संगतिः शिक्षापत्र्याः भागवतेः स्कन्दपुराणस्य च साक्षात् उद्धरणैः मम पक्षः समर्थ्यते। अतः प्रारम्भे विषयः, अस्य सत्रस्य प्रमुखविषयः अस्ति स्वामीनारायणसम्प्रदायस्य इष्टदेवता का इति विषयः। संशयः, कः इष्टदेवः अस्मिन् सम्प्रदाये, कस्य उपासना क्रियते, कः मन्त्रः अस्य सम्प्रदायस्य दीक्षायै दीयते, कृष्णशरणमन्त्रः उत स्वामिनारायणमन्त्रः। अहं तु सिद्धान्तपक्षः एतत् प्रतिपादयामि यत् शास्त्रसम्मतः अस्य सम्प्रदायस्य एकमेव इष्टदेवता इति राधाकृष्णौ। एकमेव इष्टदेवता इति राधाकृष्णौ। शिक्षापत्र्याः प्रमाणेन, शिक्षापत्र्या प्रमाणेन सहजानन्दस्वामी एव स्वशिष्येभ्यः उक्तवान्, राधाकृष्णसेवां कुरुत, न स्वस्य सेवा, न स्वस्य सेवा, न स्वस्य मन्त्रः, केवलं कृष्णशरणमन्त्रः एव अस्य सम्प्रदायस्य मूलमन्त्रः इति। एतत् पुनः पुनः स्पष्टतया वक्तव्यम्। मम प्रश्नः न तु अयं यत् मम प्रश्नः न तु अयं सहजानन्दस्वामी भगवतः अवतारः अस्ति वा न। मम प्रश्नः न तु अयं यत् सहजानन्दस्वामी भगवद् अवतारः अस्ति वा न। मम मूलप्रश्नः अयं, मूलप्रश्नः अयं, स्वामीनारायणसम्प्रदायस्य शिक्षापत्रे अनुसारः इष्टदेवता कः, इष्टदेवता कः। सहजानंद स्वामी कस्य देवस्य सेवा स्वशिष्येभ्यः आदेश दत्तवान् इति प्रश्न। राधा कृष्णयोः सेवा वा स्वस्य सेवा, स्वस्य सेवा वा राधा कृष्णयोः सेवा, दीक्षा मंत्रः कृष्ण शरण मंत्र वा अन्यः। प्रथमः प्रकारः वस्तुनिष्ठ अवतार विचारः। वेदशास्त्रेषु, वेदशास्त्रेषु ये भगवतः अवताराः स्पष्टतया नामरूपेण प्रतिपादयिताः ते एव वस्तुतत्त्वः अवतारः। श्रीमद्भागवते महापुराणे अनन्ताः अवताराः इत्युक्तम्, किन्तु तेषु कियन्तः अवतारः एव अंश, कला, आवेश, पूर्ण, व्यूह आद्य आकारैः स्पष्टतया निर्दिष्टाः। स्कान्दपुराणे विष्णुमाहात्म्ये मया पूर्वमुक्त यत् मया पूर्वमुक्तं यत् नारायणमुनीति पदं बद्रिका आश्रमे स्थितं नरनारायणयोः रूपं निर्दिशति, न तु सजानन्दस्वामिनं, न तु सजानन्दस्वामिनं। सः धर्मदेवस्य पुत्रः कोशलदेशे स्थितः इति एतदपि तत्र सम्बन्धः सन्दर्भः। नारायणमुनि इति पदं
बद्रिका आश्रमे स्थितं नरनारायणयोः रूपं निर्दिशति। एतत् मनसि स्थाप्यताम्। मम आशयः न भवति यत् सहजानन्दस्वामी भगवतः अवतारः न, किन्तु प्रश्नस्य मूर्धनस्य तत्त्वम् अयं यत् इष्टदेवता कः? इष्टदेवता शिक्षापत्र्याः अनुसारं राधाकृष्णौ एव, न तु अन्यः कश्चन। मन्त्रः अपि कृष्णशरणमन्त्रः, न स्वामिनारायणमन्त्रः, न स्वामिनारायण इति मन्त्रः। द्वितीयप्रकार द्वितीयः प्रकारः उपासनामूलकः अवतारविचारः। शास्त्रेषु उपासनायाः सुस्पष्टा विधिः अस्ति। अनुत्कृष्टस्य उत्कृष्टत्वेन उपासना दृश्यते, न तु उत्कृष्टस्य निकृष्टत्वेन इति एतत् तैत्तिरीये उपनिषदि। उदाहरणं, मनो ब्रह्मेति व्यजानात्, अन्नं ब्रह्मेति व्यजानात्, गुरुः साक्षात् परब्रह्म इत्यादि श्रुतिवाक्यानि एतानि सर्वाणि निकृष्टस्य उत्कृष्टत्वेन उपासना वा अनुत्कृष्टस्य उत्कृष्टत्वेन उपासना इति अस्य द्योतकानि। मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव इति आदयः अपि अस्यैव व्याख्यानस्य अङ्गानि। यदि कश्चन आचार्यः स्वशिष्येभ्यः भगवतः श्रीकृष्णस्य प्राप्तिसाधनरूपेण मार्गदर्शनं करोति, तर्हि सः आचार्यः भगवद्रूपेण पूज्यते। एषा शास्त्रसम्मता परम्परा। एवं सहजानन्दस्वामी शिक्षापत्र्यामेव स्पष्टमुक्तवान्। इष्टदेवता का शिक्षापत्र्याः अनुसार राधाकृष्णौ एव। मन्त्र अपि श्रीकृष्णशरणं कृष्णशरणमन्त्रः, न तु स्वामिनारायण इति मन्त्रः। शिक्षापत्र्यामेव स्पष्टम् उक्तवान्, स श्रीकृष्णः परं ब्रह्म भगवान् पुरुषोत्तमः उपास्य उपास्य इति उपास्य इष्टदेवो इष्टदेवः इष्टदेवः उपास्य इष्टदेवः उपास्य इष्टदेवो नः सर्वाविर्भाव कारणम्। उपास्य इष्टदेवः केवलं श्रीकृष्णः। मतं विशिष्टाद्वैतं मे गोलोको धाम चेप्सितं, तत्र ब्रह्मात्मना कृष्णसेवा मुक्तिश्च गम्यताम्। कृष्णपदेन दीक्षायाः सर्वोत्तमत्वं व्यञ्जयति। धर्मेण रहिता कृष्णभक्तिः कार्या न सर्वथा। अज्ञनिन्दा भयान्नैव त्याज्यं श्रीकृष्णसेवनम्। कृष्ण कृष्णावताराणां खण्डनं यत्र युक्तिभिः कृतं स्यात्तानि शास्त्राणि न मन्यानि कदाचन। कृष्णभक्तेः स्वधर्माद्वा पतनं यस्य वाक्यतः स्यात्तन्मुखान्न वै श्रव्याः कथा वार्ताश्च वा प्रभोः इति शिक्षापत्र्यामेव स्पष्टम् उक्तवान्। स्वसेवां न कदाचिदपि सः उपदिष्टवान्। स्वसेवां न कदाचिदपि स्वसेवां न कदाचिदपि स उपदिष्टवान्। अतः एव स्वामिनारायण संप्रदायस्य एकमेव इष्टदेवता इति श्रीराधाकृष्णौ
न तु सहजानंद स्वामी। एषा व्याख्या न केवलं तार्किकता किन्तु शास्त्रप्रमाणेन अपि दृढतया स्थापितमस्ति। एतेन युक्त्या मम प्रार्थना यत् सर्वे विद्वांसः एतद् विचारयन्तुः, तत्त्वतः चिन्तयन्तुः, तथा च भगवतः श्रीकृष्णस्य प्राप्त्यर्थं सत्यमार्गं स्वीकरोतु। जय श्री कृष्ण सर्वेभ्यः।